ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदं। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। कृपया रटन्तु। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरम् असन्दिग्धम् सारवत् विश्वतोमुखम् सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः सूत्रं सूत्रविदो विदुः। सूत्रलक्षणानि कानि एतानि एव। कति लक्षणानि? षड् लक्षणानि। अस्मिन् विषये अपि प्रश्नः अस्ति परीक्षायां। सूत्रलक्षणानि कानि इति प्रश्नः अस्ति चेत् अल्पाक्षरम् अल्पाक्षरम् इत्युक्ते किम्, असन्दिग्धम् इत्युक्ते किम् इति लिखितव्यम्। माहेश्वरसूत्राणि अपि अस्ति। माहेश्वर प्रत्याहारः भवति। प्रत्याहारे के वर्णाः सन्ति इति लेखनीयम्। कंठस्थं करणीयम्। यथा सूत्राणि वर्तन्ते क्रमेण स्मरणं करणीयं, स्मर्तव्यं। प्रत्याहारान्ते के वर्णाः अस्ति इति। कृपया सम्यक् पठन्तु। अस्तु जी, अवश्यं। सूत्राणि सन्ति, तेषां मध्ये प्रथम चत्वारि सूत्राणि अच् प्रत्याहारे समाविश्यन्ते। शेष अन्यसूत्राणि पञ्चमसूत्रात् आरभ्य चतुर्दशसूत्रपर्यन्तं हल् प्रत्याहारे समाविश्यन्ते। एतावदेव। जश् इति किं, हश् इति किं, खर् प्रत्याहारे के वर्णाः सन्ति इति ज्ञातव्यम्। मुख्यप्रश्नः ऐवुन् ऋलक् एओङ् ऐ औच् हयवरट् लन्
लण् न्यामाङ्गणनं न्यामाङ्गनम् जभै जभै घढधश गढधश जबगडदश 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 खफ छठथ छटतौ खफ खफ छठ छठथ चटतौ चटतौ कपै कपै शशसल शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि सूत्राणि अहं प्रत्याहारं वदामि भवती वदतु प्रत्याहारे के वर्णाः सन्ति इति अस्तु जि अस्तु अक् आ अ, इ उ ऋ ल ऋ एच् ए ओ ऐ औ ओ ऐ औ एङ् ए ओ ऐ ए ओ ए एव ओ क्षम्यताम् ए ओ मात्रम् अच् सर्वे आ, सर्वाणि स्वरा उ, अक्षराणि स्वराक्षराणि सर्वाणि हश् तालव्यषकार इत् वर्णः तु तालव्यषकार हश् हय वर यवर ल ञ म ग ण न जभ गढ धश घटध गढध जब गडद मृदुव्यञ्जनानि अनन्तरं हयवर मृदुव्यञ्जनानि हय अन्तस्थवर्णाः अनन्तरम् ऊष्म अन्तिम ऊष्म मृदु व्यञ्जनम् अस्तु अनन्तरं ञम् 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 यस् ञ म ङ ण अनुनासिक स्वराः कति स्वरा पञ्च कति व्यञ्जनानि पञ्च पञ्च अनन्तरं झष् जभ गढ ध चतुर्थस्वराः सर्वेषु वर्गेषु स्थितं स्वराः चतुर्थ व्यञ्जनानि वर्गचतुर्थाः चतुर्थव्यञ्जनानि वर्गचतुर्थाः एव अनन्तरं झष् झ भ घ ढ ध खर् जबगडद वर्ग तृतीय व्यञ्जनानि खर् ख फ छ ठ थ छठ तावदेव खर् रेपपर्यन्तं न खव् कर्कषव्यञ्जनानि कप शश अपि आं जि अनन्तरं यण् यण् सम्यक् नागेश्वरसूत्राणि यस् एते प्रत्याहाराः मुख्याः अस्तु जि सूत्रेषु द्रष्टुं शक्यते यथा इको एनचि सूत्रे यन् प्रत्याहारः दृश्यते किल तद्वदेव करवसानयोः विसर्जनीयः इत्यस्मिन् सूत्रे खर् प्रत्याहारः दृश्यते शर् अपि वाशरि इति सूत्रे शर् प्रत्याहारः दृश्यते अतः एव मुख्य प्रत्याहारः इति अनन्तरम् अकुकविसर्जनीयानां कण्ठः अकुह विसर्जनीयानां कण्ठः यशानां तालु इचुयशानां तालु ऋटुरसानां मूर्धा ऋटुरषाणां मूर्धा ऋतुरसानां दन्ताः
लितुलसानां ऋतुलसानां गन्धाः गन्धाः ऊपु उपध्मानीयानाम् ओष्ठौ ऊपु उपध्मानीयानाम् उपध्मानीयानाम् ओष्ठौ ओष्ठौ यामाङ्गाननानां नासिका च यामाङ्गाणानां यामाङ्गानानां नासिका च एदैतो गोकण्ठतालु एदैतोः एदैतोः कण्ठतालु कण्ठतालु ओदौतो गोकण्ठ ओष्ठम् ओदौतोः ओदौतोः कण्ठ कण्ठ ओष्ठम् ओष्ठम् पकारस्य दन्त ओष्ठम् पकारस्य पकारस्य दन्त दन्त ओष्ठम् ओष्ठम् जिह्वामूलीयस्य जिह्वामूल्यम् जिह्वामूलीयस्य जिह्वामूल्यम् मूल्यम् नासिका अनुस्वारस्य नासिका नासिका अनुस्वारस्य अनुस्वारस्य रामो राजमनिः सदा विजयते रामं रमेशं भजे रामो रामो राजमणिः सदा राजमणिः सदा विजयते विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामेणाभिहता निशाचरचमूः निशाचरचमूः रामाय रामाय तस्मै तस्मै नमः नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामान्नास्ति परायणं परतरं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामे चित्तलयः सदा भवतु मे भो भो राम राम मामुद्धर संहितैकपदे नित्या संहितैकपदे नित्या नित्या धातोपसर्गयोः नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु नित्या समासे वाक्ये तु सा विवक्षामपेक्षते सा विवक्षामपेक्षते विवक्षामपेक्षते Idanim sandhi is a must in the case of the following situations. Idanim samskata anuvada kurmaha. Katham karaniyam vadatu. Sandhi is a must in the case of following situation. Vadatu samskrta anuvadam. Sandhi karyani अवश्यं avashyam सन्धिकार्यस्य नियमाः सन्धि कार्याणि न नियमाः सन्धिकार्यनियमः अनन्तरमस्ति सन्धि कदा कुत्र भवति सन्धि कदा संहिता अथवा सन्धिः when the letters get close proximity between सन्धि is a must सन्धिकार्याणि अथवा सन्धिकार्याणि अधोदत्तानि अधोदत्तानां अत्र प्रथमः अधोदत्तानाम् अवसरे अवश्यं भवति किल सन्धिकारिणी अधोदत्तानाम् अवसरे अवश्यं भवति कदा बिट्वीन् प्रातिपदिकम् एंड प्रत्यय प्रातिपदिक प्रत्ययोः मध्ये भवति अवश्यं भवति अनन्तरं बिट्वीन् धातु एंड धातु प्रत्ययोः मध्ये
धातु प्रत्ययोः मध्ये अवश्यं भवति। धातु प्रत्ययोः मध्ये अनन्तरम् उपसर्गः उपसर्गः धातोः मध्ये मध्ये धातोः मध्ये अनन्तरं बिट्वीन् द वर्ड्स् समासमध्ये न समासे समासे वर्तमानानां पदानां मध्ये अस्तु जि। वर्तमानानां पदानां मध्ये अवश्यं भवति। उपरि उक्तम् एक्सेप्टिंग द अबव उपरि उक्तं वर्जयित्वा उपरि उक्तं स्थितिं वर्जयित्वा उपरि उक्तं स्थितिम् उपरि उक्तं किं वर्जयित्वा स्थितिं वर्जयित्वा अन्य स्थाने अन्य अथवा किं वदामि उपरि उक्तं स्थितिं वर्जयित्वा in all other situations अन्य स्थाने सन्धिः विकल्पेन भवति। yes सन्धिः सन्धिकार्यम् अथवा सन्धिः एव सन्धि अथवा सन्धिकार्यं सन्धि विकल्पेन भवति। तत्तु वक्तुः विवक्षाम् अपेक्षते एव किल। आं जी। उपरियुक्तं तदपि सन्धि कर्तुं शक्यते। उपरि प्लस् उक्तं किं भवति उपर्युक्तम् उपर्युक्तं किं सन्धिकार्यं सन्धिकार्यं किम् उपरि प्लस् उक्तं यान्तावन्त आदेशः यन् सन्धिः एव यन् सन्धिः। अस्तु जि। उपरि इति इकारः अस्ति किल इक् वर्णः अनन्तरम् उक्तम् उकारः अस्ति इकारस्थाने आं जि। यकारस्य यनः आदेशः भवति। उपर्युक्तं स्थितिं वर्जयित्वा अन्यस्थाने सन्धिकार्यं विकल्पेन भवति। अत्र पश्यतु स्वरसन्धि नियमाः स्वरसम्बन्धीनि अथवा स्वरसन्धि नियमाः स्वरसन्धि सम्बन्धिनी अथवा संबंध स्वरसन्धि संबंध नियमाः। सवनदीर्घः दृश्यते एव। अनन्तरम् आं जि। अत्र इदानीं पश्यतु प्रातः एतानि सन्धि कार्याणि दृष्टानि तानि एव इदानीमपि वयं पश्यामः। सूत्रपाठं दृष्ट्वा पुनः एकवारं पठामः। प्रातः सूत्रपाठं न दृष्टं किल। इदानीं सूत्रपाठं दर्शयामि। पश्यतु प्रकृतिभावः अनन्तरं
वृद्धिसन्धि इति कानिचित् सन्धिकार्याणि प्रातः दृष्टानि एव, तदेव अत्रापि इदानीमपि पश्यामः। सवर्णदीर्घसन्धि इति जानीमः, यञ्सन्धिः, अनन्तरं गुणसन्धिः अस्ति, अनन्तरं वृद्धिसन्धिः अस्ति। अत्र पश्यतु, वृद्धिसन्धिः अत्र 01 इति मया दत्तं। वृद्धिसन्धिः 01 इति किल, तत्तु उत्सर्गः वृद्धिरेचि, अवर्णात् एचि परे पूर्वपरयोः वृद्धिः आदेशः भवति। कुत्र अस्ति एतत् सूत्रं? सूत्रसङ्ख्या का? 6188 षष्ठोऽध्याये प्रथमपादे अष्टाशीतिः सूत्रं 6188। अत्र पश्यतु, सूत्रपाठं पश्यति किम्? आं जी। 6188 वृद्धिः एचि, वृद्धिः एचि। अत्रापि पश्यतु, अत्रापि सन्धिः कथमस्ति इति। अत्र टैप् करोमि, पश्यतु, वृद्धिः प्लस् किमस्ति? वृद्धिरेचि, वृद्धिः प्लस् एचि, एच् किं भवति अत्र किमस्ति? विसर्गः अस्ति किल? आं जी। विसर्गात् पूर्वं कः वर्णः अस्ति तत्र? इकारः अस्ति। न, पूर्वम् इत्युक्ते न पूर्ववर्णः। पूर्वम् इत्युक्ते पूर्व विसर्गात् पूर्वम् इत्युक्ते विसर्गस्य स्थाने पूर्वं। रुङ्, रेफ, रु अस्ति किल? वृद्धिः। आं जी। आं जी। तत्तु पद वृद्धि इति प्रातिपदिकं। यथा मतिशब्दं जानाति किं? मतिः आं जी। तद्वत् वृद्धि इति वृद्धयः इति मतिशब्दवत् भवति। वृद्धि प्रातिपदिकम्। अनन्तरं किं भवति? प्रथमाविभक्ति एकवचन रूपं वृद्धिः भवति। कथं भवति? तत्र तु सु इति प्रत्ययः योजयित्वा वृद्धिस् इति भवति, सकारः भवति, पदान्तसकारः, तत्कारणात् सकारस्य स्थाने रु आदेशो भवति, अतः वृद्धिरु इति। एतत्तु जानीमः एव किल? आं जी। वृद्धिरु, अत्र रु एव अस्ति। विसर्गात् पूर्वम् अत्र रु अस्ति। रु इत्युक्ते केवलं रेप एव। रेपस्य स्थाने विसर्गादेशः भवति। कदा भवति? कर अवसानयोः। अत्र तु खर् नास्ति, केवलम् अवसानः एव। अवसानः इत्युक्ते विरामः। वृद्धिः इति एकपदमस्ति, अनन्तरम् एचि इति अन्यपदमस्ति, तयोः मध्ये अवसानमस्ति। तत्कारणात् रेपस्य स्थाने विसर्गः भवति किल? आं जी। यस्। इदानीं सन्धिं कृत्वा किं भवति पश्यतु। वृद्धिः पूर्वं किमस्ति? रेप एव अस्ति। सन्धि कार्यं भवति, अतः एव पूर्वं किमस्ति? रेपः एव अस्ति। रेपः एव अत्र भवति इति ज्ञातव्यं। विसर्गस्य स्थाने रेपः एव अस्ति। सन्धिं कृत्वा किं? अत्र सन्धिः न भवति, केवलं मेलनमेव भवति। वृद्धि रेचि इति भवति। वृद्धि रेचि एतदपि दृष्टमेव पूर्व विसर्गसन्धि विषये दृष्टमेव। वृद्धिरेचि। Understand? Yes, जी। Yes. This we have to infer. एतत् अत्र किमपि सूत्रं नास्ति। यदि विसर्गः रेप रु अस्ति किल, पूर्वम् अवर्णः अस्ति चेत् परः अवर्णः अथवा हश्वर्णः अस्ति चेत् एव उकारः आदेशः भवति, यकारः आदेशः भवति इति। एतत् तानि सर्वम् अस्माभिः दृष्टानि एव पूर्वम्। अत्र पूर्वं तु इकारः एव अस्ति, अतः केवलं मेलनमेव भवति। वृद्धिरेचि इति। सम्यक्। इदानीं पश्यतु, वृद्धिरेचि इति सूत्रमस्ति, वृद्धिः एचि इति। अस्मिन् सूत्रे आत् पूर्वपरयोः एते अनुवृत्तयः सन्ति। अनुवृत्तिरूपेण
अनुवृत्ति आगच्छन्ति पूर्वप्रयोगस्थाने अधिकारः अस्ति संहितायामपि अधिकारः अस्ति अवर्णात् एचि परे पूर्वप्रयोगस्थाने वृद्धिः आदेशपति इति ज्ञातव्यम् अत्र सूत्रपाठं पश्यतु अत्र इदानीं सूत्रपाठे वृद्धिरेचि अत्र वृद्धिः इति पदं वृद्धिः इति पदं कति सूत्रपर्यन्तम् अनुवृत्तिरूपेण गच्छति कति सूत्रं पर्यन्तं गच्छति 89 पर्यन्तं 92 वृद्धिः तु प्रथमपदं किल आं जी वृद्धिः प्रथमपदम् अस्तु जि एचि तु आं जि अनन्तरं द्वितीयपदं 89 वृद्धिः प्रथमपदं 92 सूत्रपर्यन्तं गच्छति अनन्तरं एचि अनुवृत्तिरूपेण गच्छति द्वितीयपदं 89 पर्यन्तं गच्छति 89 पर्यन्तं गच्छति 89 तु अनन्तरम् अस्ति किल 89 एति यदिति ऊट्सु तत् सूत्रपर्यन्तम् एचि गच्छति पश्यतु इदानीम् अत्र वृद्धिः इति पदस्य का विभक्तिः वृद्धिः प्रथमा विभक्ति वृद्धिः इति प्रथमा विभक्तिः अस्ति प्रथमा विभक्ति कारणात् विभक्ति प्रथमा विभक्ति तत्कारणात् कः तत् किं सः तस्य नाम किम् आदेशः भवति वृद्धिः एव आदेशः अतः अस्मात् सूत्रात् आरभ्य 88 सूत्रात् आरभ्य 90 सूत्रपर्यन्तं वृद्धिः एव आदेशः भवति पश्यतु वृद्धिः एव आदेशः भवति 88 वृद्धिरेचि वृद्धिः अस्ति 89 अपि वृद्धिः एव भवति अनन्तरम् आटश्च प्रातः दृष्टं किल पूर्वकक्षायाम् आटश्च वृद्धिः दृष्टम् उपसर्गात् धृति धातु अपि दृष्टमेव 92 सूत्रपर्यन्तं वा सुपि आपिशलेः सूत्रपर्यन्तं वृद्धिः अनुवृत्तिरूपेण आगच्छति अतः एव अत्र अस्मिन् टैब्युलर् कालम् पश्यतु दत्तम् अत्र वृद्धिः 01 इत्युक्ते वृद्धिरेचि केवलं वृद्धिसन्धिः अवर्णात् एचि परे वृद्धिः भवति इति अनन्तरं वृद्धिः 02 अत्र किमस्ति when art is followed by ajadi dhatu then both the purva and para will be replaced by vriddhi letter artascha 6190 asti kila 6190 atra pashyatu sutrapatam pashyatu artascha kevalam artascha eva asti atah cha artascha ityukte kim artascha iti sutramasti सूत्रार्थः कः कथं सूत्रार्थं ज्ञातुं शक्यते केवलम् आटश्च एव अस्ति कानि पदानि अनुवृत्तिरूपेण अत्र आगच्छन्ति कानि पदानि वदतु वृद्धिः अस्ति वृद्धिः अवर्णः अस्ति जि अवर्णः कुत्र अवर्णः अस्ति आ इति अस्माभिः अवर्णः इति कुत्र अवर्णः अस्ति आद् अस्ति अकारः अत्र आद् गुणः 96 अस्ति किल आद् तत्तु अत्र अनुवृत्तिरूपेण आगच्छति तत्तु 96 इति किमर्थम् अत्र 96 पर्यन्तं गच्छति किन्तु अत्र अस्मिन् सूत्रे तस्य किमपि प्रयोजनं नास्ति आदिति आटश्च इति सूत्रे आदिति पदस्य किमपि प्रयोजनं नास्ति अतः अनुवृत्तिरूपेण न आगच्छति अस्मिन् सूत्रे आदिति 87 सूत्रे आद्गुणः सूत्रे अस्ति किल तत्तु 96 सूत्रपर्यन्तं गच्छति किन्तु अस्मिन् सूत्रे आटश्च इति सूत्रे तस्य किमपि प्रयोजनं नास्ति किमपि
प्रयोजनं नास्ति अतः किं भवति जी वृद्धिः। तर्हि आतः इट् इट् इत् संज्ञा पर्यन्तं वर्तमानानाम् अक्षरान् गणनां करणीयं वा जी पुनः वदतु तर्हि आतः इट् इति इत्संज्ञा पर्यन्तं वर्तमानानाम् अक्षराणां गणनां करणीयम् आटः इति एतत् न प्रत्याहारः आटः न प्रत्याहारः कुत्र अस्ति आकारः मागेश्वरसूत्रे दीर्घ आकारः अस्ति वा? न अस्ति नास्ति नास्ति जी केवलं ह्रस्व अकारः एव अस्ति मागेश्वरसूत्रे अटः आं जी। चेत् वक्तुं शक्यते अकारात् आरभ्य हयवरट् सूत्रपर्यन्तम् अत्र तु आकारः अस्ति आटः अस्ति आटः इत्युक्ते आट् इति आगमः अस्ति आगमः इत्युक्ते किम् अडिशन् अडिशन् आगमः तु मित्रवत् भवति अत्र आट् अत्र पश्यतु वृद्धिसन्धिः 02 पश्यति किल टकारः तु आं जी। इत् वर्णः तस्य गणनं न भवति टकारः तु इत् वर्णः आट् इति अस्य कंटेंट भवति केवलम् आकारः एव टकारः तु इत् वर्णः अतः टित् भवति आट् इति आगमः भवति आट् इति आगमः इत्युक्ते स्थानिनः सह भवति न स्थानिनः उपरि भवति स्थानिनः पूर्वं वा अथवा परं वा भवति अतः एव मित्रवत् आगमः इति वदति यदि आगमे किमपि आगमे टकारः इत् रूपेण वर्तते चेत् किं भवति तदागमः स्थानिनः पूर्वम् आगच्छति इदानीं पश्यतु यदि अत्र x इति स्थानी अस्ति इदानीम् आगमः भवति कः आगमः आट् आगमः भवति अत्र आकारः केवलम् आकार एव टकारः तु इत् वर्णः अनुबन्धं किं करणीयम् अनुबन्धस्य अपनयनं करणीयम् अपनयनं कृत्वा केवलम् आकारः एव अस्ति आकारः एव आट् इति अस्य कंटेंट भवति अत्र टकारः टित् वर्णः अतः आगमात् स्थानिनः पूर्वम् आगच्छति आकारः आगच्छति यदि आगमः यदि इत् वर्णः ककारः अस्ति चेत् किं भवति स्थानिनः परम् आगच्छति इति एतदेव आगमविषये एतत् विषयं ज्ञातव्यम् आगमे टकारः इत् रूपेण वर्तते चेत् स्थानिनः पूर्वम् आगच्छति यदि ककारः अस्ति चेत् स्थानिनः परम् आगच्छति अवगच्छन्ति अंडरस्टैंड आं जी प्रायः जी okay this is a bit confusing okay what confusing see understand agama is that which is added to the sthani right yes जी that which replaces a sthani is called what adeshah mitravat bhavati that which doesn't replace sthani but gets added to the sthani right when you said added to the sthani that addition can be done either before the sthani here atra x iti sthani asti स्थानिनः पूर्वमपि भवितुं शक्यते किमपि आगमः कोऽपि आगमः स्थानिनः परमपि भवितुं शक्यते कोऽपि आगमः
So you can add a sthani either before the, you can add agama before the sthani or after the sthani, right? Now I give an agama to you. Now what will you do? I give you an agama and tell you, you please add that to the sthani. X is the sthani. Now where will you add? The meeting will end. After the I'll X. send you the link again. Yeah. Where will you Okay, add? Ji. After the X. No, you cannot send. Did I tell after the X? I asked No. Kausalya to come with Arpita. Then you should ask before Arpita or behind Arpita, in front of Arpita or after. You have to ask. You cannot take for granted that I will come after Arpita. No. You have to ask me Yes, where. Right? You have to ask where. Before you want to add or after you want to add. Will you ask or not? Ask or not? Yes, Ji, I will. That is what it is. Join, Ji. कृपया पश्यतु अत्र आगमः पूर्वमपि भवितुं शक्यते अथवा स्थानिनः परः अपि भवितुं शक्यते। यदि आगमे टकारः इत् वर्णे इत् रूपेण भवति चेत् सः आगमः स्थानिनः पूर्वं भवति। यदि आगमे ककारः इत् वर्ण रूपेण वर्तते चेत् स्थानिनः परम् आगच्छति। आगमः मित्रवत् भवति, अतः पूर्वमपि भवितुं शक्यते परः अपि भवितुं शक्यते। कदा भवति पूर्वं? यदि आगमः तित् आगमः भवति चेत्। किमर्थं तित् इति संज्ञा अस्य आगमस्य? टकारः इत् वर्णः किल, अतः अस्य आगमस्य नाम किं? तित् आगम। अवगच्छन्ति? आं जी। यदि ककारः अस्ति चेत् तस्य किं नाम? यदि आगमे ककारः इत् वर्णः चेत् कित् आगमः भवति। तित् आगमः कित् आगमः कित् आगमः तित् आगमः स्थानिनः पूर्वं भवति। स्थानिनः पूर्वं भवति। कित् आगमः स्थानिनः परं भवति। आटश्च अत्र आट् इत्युक्ते आगमः। आट् इति तित् आगमः कुत्र भवति? पूर्वं वा परं वा स्थानिनः? वदतु। पूर्वं जी। पूर्वं भवति। यदि कौसल्या यदि भवति तित् चेत् अर्पितायाः पूर्वं भवति। You will stand in front of Arpita, right? So yes, takara is a it letter. तस्य गणनं न भवति, केवलम् आ इति एव भवति। टकारस्य अपनयनं कृत्वा आट् इति आगमस्य किमस्ति? आगमस्य कंटेंट किं? केवलम् आ एव। टकारः इत् वर्णः, तस्य गणनं न भवति, अतः तस्य आ एव, केवलं कंटेंट आ एव अस्ति। आकारः कुत्र भवति? स्थानिनः पूर्वं वा परं वा? पूर्वं भवति। किमर्थं? टकारः अत्र इत् वर्णः, टित् कारणात् आगमः टित् कारणात् स्थानिनः पूर्वं भवति। अवगच्छति? आं जी, स्पष्टमस्ति जी। अत्र एतत् टित् आगमः स्थानिनः पूर्वं, कित् आगमः स्थानिनः परं भवति। आट् इत्युक्ते आट् आगमः। When art is followed by ajadi dhatu, संस्कृते अनुवादं कुर्मः। आटः
कुत्र अस्ति? आट् आगमात् पश्यतु, आट् आगमात्, आट् आगमात् किम् अस्ति? आट् आगमात्, आट् आगमात् किम् अस्ति? टित् अस्ति। न न, आट् इस् फॉलोड by अजादि धातु, अच्, अजादि धातु, आट् followed by अजादि धातु, आच्, आट् आगमात्, अच् अजादि, अजादौ, अजादौ धातौ, परो धातौ परे किं भवति? पूर्वपरयोगो स्थाने किं भवति? आदेशः आट् आगमात् अजादौ धातौ परे पूर्वपरयोगो स्थाने वृद्धिः आदेशः भवति। एतदेव दृष्टम्। Understand? अवगच्छन्ति? When art is followed by ajadi dhatu, purva and para will be replaced by vriddhi letter. We are saying in the morning the same thing. I'm repeating. I'm not repeating anything new. Art agamat ajadau dhatau pare. When art agama is followed by ajadi dhatu, kutra samhitayam etat samhitayam vishaya purva parayogo sthane vriddhi आदेशः भवति। अत्र उदाहरणं पश्यतु। उदाहरणम् अट् इति धातुः अस्ति। अट् इति धातुः, अत्र आट् इति आगमः अस्ति। आट् आगमः भवति, कण्टेण्ट् तु केवलम् आकारः एव। आ प्लस् आ किं भवति? आ एव भवति। आ इति न सवर्णदीर्घः किन्तु वृद्धिः भवति। अतः अट् इति धातोः लङ्लकाररूपम् आटत् भवति। दृष्टमेव पूर्वं प्रातःकक्षायां दृष्टमेव। तद्वदेव अत्र इच् इति धातुः अस्ति। लङ्लकाररूपम् अत्र पश्यतु। आट् इति आगमं कृत्वा आगमः अत्र आगमः टित् आगमः धातोः पूर्वं भवति। अत्र आ प्लस् इ पूर्वपरिवस्थाने अत्र अवर्णः अनन्तरं इकारः किं भवति? अवर्णात् अचि परे गुणः भवितव्यं, किन्तु अत्र आकारः तु आट् आगमः। तत्कारणात् आ प्लस् इ इति गुण आदेशं निषिध्य वृद्ध्यादेशः भवति। आ प्लस् इ इति तयोः स्थाने ऐ आदेशः भवति। ऐच्छत् इति रूपम्। इष् धातोः लङ्लकार रूपम् ऐच्छत्। Understand? Yes, ji. You know lung, that's why I asked in the morning. Lung form, lut, lung, lot, ling, ashir, ling, with all those things. So at is a dhatu. For there you don't see much difference. A plus a, it is savana dirgha sandhi. If you do, you get a only. But this sandhi, if you do also, you will, the adesha, if you do also, you will get a only. Therefore, you don't see much difference. At dhatu, lat lakara rupam would be atati, atataha, atanti. Lang lakara rupam atat, atatam, atan. So there a is there, that you don't see much difference, because savana dirgha rupam also a, vriddhi also it is a, but here you can clearly see the difference. That's why I gave two examples here. Here ich dhatu, ichchati, ichtaha, ichanti, lat lakara rupam, lang would be a plus e, supposed to be a guna adeshaha, kintu आट आगमात् अजादौ परे। एतदेव स्थितिः अत्र। This is the condition here. अतः पूर्वपरयोस्थाने गुण सन्देहे निषिध्यं भवति, गुण निषेधः भवति, वृद्धि आदेशः भवति। पूर्वपरयोस्थाने वृद्धिः एव आदेशरूपेण आगच्छति। अत्र ऐच्छत् इति रूपं, तदेव आटश्च इति। अत्र पश्यतु, सूत्रपाठं पश्यतु। सूत्रपाठे केवलम् आटश्च इत्युक्ते आट् आगमात्, अत्र इको एन अचि इति सूत्रात् अच् इति
पदम् अनुवृत्तिरूपेण आगच्छति अचि आटः अचि परे अत्र केवलम् आटः अचि परे एव अस्ति मया एव अत्र धातु इति दत्तं किन्तु सूत्रे अत्र अनुवृत्ति के अनुवृत्तयः अस्ति वृद्धिः अस्ति अनुवृत्तिरूपेण वृद्धिः अस्ति अनन्तरम् अचि अस्ति केवलं द्वे पदे एव अस्ति पूर्वपरयोः अपि अस्ति पूर्वपरयोः पूर्वपरयोः अस्ति आटागमात् अजादौ दाति इति मया दत्तं यदि न इच्छति चेत् केवलम् अचि वर्णे परे अपि लिखितुं शक्यते अच् वर्णे परे अजादौ धातु परे अथवा अच् वर्णे परे पूर्वपरयोः स्थाने वृद्धिः आदेशः भवति अवगच्छति इदानीं 6190 आटश्च सूत्रम् आं जी कौसल्या जी शाम्भवी जी एनी डाउट नास्ति जी एतत् वृत्तिसन्धिः 02 नंबर 2 इदानीं पश्यतु वृत्तिसन्धिः नंबर 3 सूत्रं किं सूत्रम् उपसर्गात् ऋति धातौ पश्यतु 61 एकनवतिः उपसर्गात् ऋति धातौ अत्र उपसर्गात् का विभक्तिः उपसर्गात् पदस्य पंचमी अनन्तरं किमस्ति ऋति इत्युक्ते किं का विभक्तिः सप्तमी विभक्तिः किं प्रातिपदिकं ऋत् इति भवति तत्र तकारः किमर्थम् अस्ति जी केवलम् उच्चारणार्थं न अत्र तकारः सवर्ण ग्रहण निषेधार्थम् अस्ति केवलं ऋकारः ह्रस्व ऋकारः परः अस्ति चेत् कस्मात् परः ह्रस्व ऋकारः भवति वदतु उपसर्गात् कस्मात् इति उपसर्गात् किल कस्मात् उपसर्गात् understand rikara should follow what should follow उपसर्गात् ऋति धातो पदस्य विभक्तिः का तदपि सप्तमी विभक्ति एव धातौ गुरौ यथा गुरुः शब्दस्य सप्तमी विभक्ति गुरौ भवति धातु शब्दस्य सप्तमी विभक्ति धातौ भवति सप्तमी ऋति धातौ यदि ऋकारादि धातु फॉलोस यदि ऋकारादौ धातौ परे कस्मात् उपसर्गात् परे अत्र पश्यतु संस्कृते लिखामः इदानीम् उपसर्गात् ऋकारादि धातौ परे किं भवति ऋकारादि धातोः प्रथमवर्णः ऋकारः आदिः इत्युक्ते प्रथमवर्णः धातोः ऋकारादि धातोः परे किं भवति पूर्वपरयोः स्थाने किं भवति पूर्वपरयोः स्थाने वृद्धि आदेशः भवति अत्र तु वृद्धिः एव भवति वृद्धिः एव अत्र किमस्ति वृद्धिः एव अधिकारः अस्ति किल अनुवृत्तिरूपेण आगच्छति अत्र वृत्तिकार्यमेव पश्यन्ति इदानीं वृत्तिकार्यमेव पश्यामः इदानीम् अतः वृद्धिः एव अनुवृत्तिरूपेण आगच्छति वृद्धिः अत्र एकः प्रश्नः भवति उपसर्गात् इति किमपि उपसर्गम् आगच्छति चेत् भवति वा न किमर्थं न भवति पश्यतु पुनः सूत्रपाठम् उपसर्ग इत्युक्ते पदमेव तस्य अन्ते कः वर्णः भवति आत् इति अस्ति पश्यतु अत्र आद् गुणः अस्ति किल आं जी 87 सूत्रम् अस्ति किल
तस्मात् सूत्रात् आत् इति पदम् अनुवृत्तिरूपेण अत्र आगच्छति उपसर्गात् आत् इत्युक्ते किम् अवर्णान्तात् उपसर्गात् आत् इत्युक्ते केवलम् अवर्ण उपसर्ग एंडिंग विथ अ और आ सो अवर्णान्तात् उपसर्गात् उपसर्ग एंडिंग विथ अ और आ उपसर्गात् धृति धातु अस्मिन् सूत्रे आदिति अनुवृत्तिः भवति अनन्तरं वृद्धिः अनुवृत्तिः भवति पूर्वप्रयोगो अनुवृत्तिरूपेण आगच्छति पश्यतु आदिति उपसर्गात् आत् आद् इति पदस्य का विभक्तिः पंचमी उपसर्गात् अपि पंचमी अत्र तयोः कः सम्बन्धः विशेषण विशेष सम्बन्धः किल आम जी adjective substantive relationship so upasarga ending with ad means what it is at means what सवर्णः आकारः केवलम् आत् इति पंचमी विभक्ति किल यथा रामशब्दस्य पंचमी विभक्ति एकवचनं रामात् आम् जी एव आत् इति पंचमी विभक्ति अस्ति प्रातिपदिकम् अ इति इत्युक्ते अकारः आकारः आकारः च तेषां सवर्ण ग्रहणं भवति अतः भाषायां केवलं ह्रस्वः दीर्घ एव भवति प्लुतः अनुदात स्वरित तेषां गणनं न भवति भाषायाम् अतः एव अत्र लिखितम् अ और आ अवर्णान्तात् उपसर्गात् उपसर्ग एंडिंग विथ अवर्ण दैट इज अकार और आकार तस्मात् किमस्ति परं परे तस्मात् परे ऋकारादि धातुः अस्ति तस्मिन् धातु प्रथमवर्णः ऋकारः अस्ति चेत् किं भवति पूर्वप्रयोगस्थाने वृद्धिः आदेशः भवति तदेव अत्र आङ्ग्लभाषायाम् अनुवादम् अत्र दत्तं when upasarga ending with akara or akara is followed by rikaradi dhatu then both the purva and para will be replaced by the vriddhi letter अत्र पश्यतु अवर्णः अस्ति अनन्तरं ऋकारः अस्ति आ प्लस ऋ अकार प्लस ऋकार अथवा आकार प्लस ऋकार किं भवति पूर्वप्रयोगस्थाने किं भवति आ प्लस ऋ वृद्धिः आदेशः भवति वृद्धिवर्णः वदतु वृद्धिवर्णः किम् नास्ति जी वृद्धि के वर्णाः वृद्धयः वृद्धिवर्णाः वृद्धि इति संज्ञा अस्ति किल आम जी वृद्धिवर्णाः वदन्तु वृद्धिवर्णाः के वृद्धिवर्णाः वृद्धिरादेश तदेव प्रथमसूत्रं आम जी न विस्मरतु वृद्धिरादेश आ ऐ औ पूर्वं दृष्टमेव वृद्धिरादेश वृद्धिः इत्युक्ते आकारः ऐकारः तथा ओकारस्य नाम don't remember all those things the beginning we saw all those things what is guna letter what is वृद्धि अष्टाध्याय्यां प्रथमसूत्रम् अस्ति वृद्धिरादेश अङ्गरूपेण अस्ति वृद्धिः अत्र पदम् आम जी पूर्वः अवर्णः अस्ति अनन्तरं ऋकारः अस्ति तयोः स्थाने वृद्धिः वदतु कस्य वर्णस्य वृद्धिः इति त्रयः वर्णाः सन्ति किल ए ओ औ ए ओ औ what is a o औ what is a o वृद्धिस्वराः ए ओ तु गुणवर्णः कथं अदेन् गुणः वृद्धिरादेश किम् अभवत् जी जी वृद्धिरादेश अदेन् गुणः इको सर्वं एव गुणवर्णाः आ ऐ औ एते एव वृद्धिवर्णाः
अतः अत्र पूर्वपरिगस्थाने आकारः वा ऐकारः वा औकारः एतयोः मध्ये एकः वर्णः आदेशरूपेण आगच्छति। न ये ओ तु गुणवर्णः। I think you forgot everything, huh? Gunavarna, what is that? Guna, you don't remember. Important. You follow what I'm teaching or nothing? Huh? I really feel very bad. Okay. After teaching you so much and don't remember what is Guna and Vriddhi, it's very sad. Remember, it's just a name, right? That's a namakaranam. That name given. We have seen Guna Sandhi, Vriddhi Sandhi. Many times we have seen, and we have seen some examples also. Please work on that. Need to remember. In morning class also, I saw when I asked simple Sandhi, they say Yen Sandhi. Where is Yen Sandhi when Savana Dirgha Sandhi is happening? Somebody answered like that. Please think. What are the Vriddhi letters? Vriddhi Radej. तत्सूत्रमपि दृष्टमेव वृद्धिः आत् ऐच् तत्र तकारः किमर्थम् अस्ति इति सर्वम् उक्तमेव पूर्वम् आकारः ऐकारः ओकारः तेषां संज्ञा एव वृद्धिः न एव अत्र कस्य आदेशः भवति वृद्धिः इति त्रयः वर्णाः सन्ति अत्र तेषां मध्ये कस्य किं करणीयं ग्रहणं करणीयम् आकारस्य वा ऐकारस्य वा औकारस्य वा वदतु अत्र अकारः अस्ति अकारः अस्य उच्चारणस्थानं तु कण्ठ ऋकारस्य तु मूर्धा आकारस्य तु कण्ठ ऋकारस्य मूर्धा आकारस्य इति आदेशः तस्य उच्चारणस्थानं कण्ठः एव ऐकारस्य तु कण्ठतालु औकारस्य तु कण्ठ ओष्ठम् अत्र ओष्ठौ कण्ठ इति किमपि वर्णः नास्ति अतः ऐ औ तेषां किं भवति गणनं न कर्तव्यं केवलम् आकारः एव अत्र भवितुं शक्यते आदेशरूपेण आ प्लस् ऋ एतयोः स्थाने अथवा आ प्लस् ऋ एतयोः स्थाने केवलम् आकारः तस्य नाम किं वृद्धिः आदेशः भवति अत्र ऋकारः अस्ति यदि ऋकारात् ऋकारस्य स्थाने अन् इति आ इ उ किमपि वर्णस्य आदेशः भवति चेत् किं भवति रेपस्य किं करणीयं रेपः परः भवति आर् इति आदेशः भवति आर् इति वृद्धिः आदेशः भवति इति एतद् दृष्टमेव पूर्वं you have to remember please see I think you don't remember anything remember on Vriddhi Sandhi yes no please tell something जी Yes, ji. Vriddhi Sandhi we have seen you can please to go through the file. I mean, we don't have time to look into detail. I told you to watch the recording in which is available in the playlist, and you will understand. But our syllabus only is Sutra, okay, not Sandhi. In fact, to teach Sandhi, Sandhi and all should have been known. I think maybe in the syllabus. I'm not sure. Or you are learning Sandhi for the first time, but you said you know Sandhi before. That's why I took it for granted also. Please remember, okay? Okay, now please note this much. Vriddhihi akaraha, aikaraha, aukaraha, tata arapi. Tesham nama eva vriddhihi iti. Atra repah kutra bhavati akarat paraha iti rivarnat ऋवर्णस्य स्थाने आदेशः आकारस्य आदेशः भवति चेत् रेपः भवति ऋवर्णस्य स्थाने पूर्वमुक्तम् अण् इत्युक्ते अकारः अथवा इकारः अथवा उकारः आ इ उ किमपि आदेशरूपेण आगच्छति चेत् आ इत्युक्ते
अ आ ये इत्युक्ते इ ई दीर्घ इकारः उ इत्युक्ते उकारः अथवा ऊकारः तेषां किमपि वर्णः ऋवर्णात् ऋवर्णस्य स्थाने आदेशरूपेण आगच्छति चेत् रेपः परः भवति अतः एव आर् इति अत्र भवति आदेशरूपेण आ प्लस ऋ तेषां तयोः स्थाने अथवा आ प्लस ऋ तयोः स्थाने आर् आदेशः भवति अत्र पश्यतु उदाहरणम् उप प्लस ऋच्छति उप इति उपसर्गः एव उपसर्गः इत्युक्ते प्रीफिक्स् अन्तिमवर्णः अकारः अवर्णः अनन्तरं किमस्ति धातुः अस्ति ऋच्छति इति क्रियापदमस्ति धातुः अस्ति धातोः प्रथमवर्णः ऋकारः अतः ऋकारादि धातुः अस्ति आ प्लस ऋ किं भवति पूर्वपरयोः स्थाने किं भवति गुणः भवति किन्तु गुणः एव भवितव्यः अत्र किन्तु अत्र सूत्रम् उपसर्गात् ऋति धातु यदि अवर्णान्तात् उपसर्गात् ऋकार धातु परे गुण आदेशं निषिध्य वृद्धिः एव भवति अतः एतत् सूत्रं गुणसूत्रस्य किम् एतत् सूत्रं अपवादः भवति गुणसूत्रस्य एतत् सूत्रं गुणसूत्रस्य आद्गुणः इति 6187 अस्ति किल तस्य सूत्रस्य अपवादः भवति अपवादः उपरुच्यति न भवति उपारुच्यति एव भवति तद्वत् एव प्र प्लस ऋच्छति अत्र प्र इति उपसर्गः अवर्णान्त उपसर्गः तस्मात् परः ऋकारः ऋकारादि धातौ अस्ति अतः प्र आ प्लस ऋ तयोः स्थाने पूर्वपरयोः स्थाने किं भवति वृद्धिः आदेशः भवति न गुणः आदेशः भवति किमर्थं गुणसूत्रस्य अपवादः एतत् सूत्रम् अतः प्रार्थ्यति इति रूपम् अवगच्छति आं जी I think you need to work on the basics. Basics have to be very strong. I think I have given the basics very strong. That's what I imagine. I'm not sure when you're not able to answer, I feel a little worried. Okay. जी sorry जी I have not done my job properly. I think I'm not sure. Udaharanam. Please work. Okay. I don't know if you. What you know, that's why I keep asking questions, whether you understand Avagachati or you understand English. Also, I keep asking in other class also I do that, not only in your class, because I want to make sure that you understand what I tell. Okay, anyway, you have to tell me. Shall we proceed? Yes. Okay. And Riddhi Sandhihi 04 6192 Svasupi Apishalehe Pashyatu atra Upasargat Riti Dhatu Drishtam Upasargat Avarnantat Upasargat Rikaradi Dhatu Pare Puru Parikostane Riddhihi Adesha Bhavati Etat Sutram tu Kunasutrasya Apavadaha Anantram Vasupi Apishalehe iti Apishalehe iti पदस्य का विभक्तिः आपिशलेहे अरेहे षष्ठी विभक्ति आपिशलि इति प्राचीन आचार्यस्य नाम आपिशलि तेषां मतेन तस्य मतेन किं भवति तस्य मतेन पश्यतु अत्र वासुपि सुपि इत्युक्ते अत्र अस्मिन् सूत्रे पूर्वसूत्रात् पश्यतु कृपया अत्र उपसर्गात् ऋति धातौ इति सूत्रम् अनुवृत्तिरूपेण आगच्छति अत्र उपसर्गात् पदमपि अनुवृत्तिरूपेण आगच्छति ऋति अपि आगच्छति धातु अपि अनुवृत्तिरूपेण आगच्छति वासुपि आपिशलेः अत्र उपसर्गात् ऋति धातौ इति त्रीणि पदानि अनुवृत्तिरूपेण आगच्छति उपसर्गात् अस्ति अनन्तरं किमस्ति उपसर्गात् ऋति अपि अनुवृत्तिरूपेण आगच्छति धातौ अपि आगच्छति अनुवृत्तिरूपेण
उपसर्गात् रति धातुः न केवलं त्रीणि अत्र आदपि आदपि अनुवृत्तिरूपेण आगच्छति कस्मात् सूत्रात् आद्गुणः गुणः उपसर्गादिति पंचमी विभक्ति आदपि पंचमी विभक्ति अतः पश्यतु अवर्णान्तात् उपसर्गात् ऋकारादि धातौ धातौ ऋकारधातु अत्र धातौ अस्ति सुपि अपि अस्ति अत्र वा सुपि आपिशले पद विच्छेदं कृत्वा सुपि प्लस आपिशलेः वा सुप्यापिशलेः अस्ति किल सुपि प्लस आपिशलेः अत्र किं सन्धिकार्यं सूत्रे सुपि प्लस आपिशलेः प्याचले किं सन्धिकार्यं कः सन्धिः अत्र ई प्लस आ या सन्धि जी ये हम्म यन् संधि जी यन् सन्धि अत्र सुपि प्लस आ सुपि इत्युक्ते सुबन्तम् सुबन्तम् इत्युक्ते नाम नामपदम् अतः सुपि सप्तमी विभक्ति अस्ति अत्र धातौ अपि अस्ति सुपि धातौ सुपि धातौ इत्युक्ते सुपि अपि सप्तमी विभक्ति अस्ति धातु अपि सुपि धातु इत्युक्ते नाम धातु धातुः किम् इति वयं जानीमः एव धातु इति किं धातु इति वर्बल रूट नाम धातु इत्युक्ते किं नाम धातु इत्युक्ते किं प्रातिपदिकात् यः धातुः प्रातिपदिकात् सी धातु मीनिंग verbal root right verbal roots the dhatu can be derived from a word it can be derived from a word I give an example yatha putra iti padamasti putraha iti padamasti tasmat dhatu iti tasmat putriyati iti dhatoh उत्पादनमपि भवति तदेव नामधातु नामधातु is dhatu derived from a nama padam understand it's called Yes, nama dhatu kriya padam is that which is derived from a dhatu and a nama padam is that which is derived from a pradipadikam a nama dhatu is that which is derived from a nama padam possible that possibility also it is there वदतु yes जी I have a doubt please जी is नाम धातु and प्रातिपदिकम are same no nama dhatu is dhatu pratipadikam is noun base nama dhatoho parah tin pratyayah bhavati pratipadikaat param supratyayah bhavati Pratipadikam will take supratyaya and you will get a namapadam. Namadhatu will take ting pratyaya and you will get a kriya padam. Understand? Okay ji yes ji Putraha iti namapadam asti. Putraha iti kim? Son. Yaha atmanam putram ichchati Pashyatu atra. Putram ichchati. Putram Ramaha Atmanam is for Swayam, for himself. Ramaha Atmanam Putram Ichchati. Atra Ichchati iti kimasti atra? Ichchati. Kriyapadam kila? Kriyapadam. Dhatoho Kriyapadam bhavati ting pratyayam yojayitva. Ramaha Putriyati Vaktum shakyate. पुत्रियति इत्युक्ते आत्मानं पुत्रम् इच्छति तदेव पुत्रियति पुत्रम् इति नामपदं तस्मात् पुत्रीय इति नामधातुः भवति अनन्तरं तिङ् प्रत्ययं योजयित्वा पुत्रियति इति भवति एतदेव नामधातु पुत्रिय एव नामधातु पुत्रियति क्रियापदं भवति अवगच्छति आम् जी वेरी गुड
Now tadvatev atah eva supi api supi iti atra asti. Supi dhatu ityukte nama dhatau pare avarnantat upasargat avarnantat संस्कृते लिखामि पश्यतु अवर्णान्तात् उपसर्गात् ऋकारादि नामधातौ परे किं भवति पूर्वप्रयोगस्थाने वृद्धिः आदेशः भवति विकल्पेन भवति वृद्धिः आदेशः विकल्पेन भवति वृद्धिः अत्र कः वृद्धिः आर् एव अत्र आर् एव आदेशः भवति किमर्थम् आर् इति अहं वदामि अवर्णान्त उपसर्गात् आ प्लस् ऋ एव आ प्लस् ऋ आ अथवा आ दीर्घाकार आ प्लस् ऋ किं भवति आर् एव भवति आर् इति वृद्धिः आदेशः भवति पूर्वप्रयोगस्थाने पश्यतु उदाहरणं प्र अवर्णान्त उपसर्गात् अत्र अन्तिमवर्णः तु अकारः एव अनन्तरं नामधातु अस्ति ऋषभीय इति नामधातु ऋषभीयति तिङ्प्रत्ययं योजयित्वा ऋषभीयति इति नाम इति क्रियापदं भवति नामधातौ प्रथमवर्णः ऋकारः अस्ति आ प्लस् ऋ तयोः स्थाने गुणः आदेशः भवितव्यः किन्तु किं भवति वृद्धिः गुणः आदेशः अपि भवितुं शक्यते विकल्पेन वृद्धिः आदेशः भवति यदि गुणः यदि वृद्धिः अपि आदेशरूपेण भवति यदि वृद्धिः न भवति चेत् गुणादेशः भवति वृद्धिः भावे यदि वृद्धिः आदेशरूपेण भवति चेत् प्रार्षभीयति इति रूपं भवति वृद्धिः अभावे किमर्थं वृद्धिः अभावे वृद्धि आदेश अभावे एतत् उत्तरं तु विकल्पेन किमर्थं विकल्पेन वा इति अत्र अस्ति वा इति इत्युक्ते आर् ऑप्शनल also it is आपिशलेः तेषां तस्य मतेन एव वृद्धिः आदेशः भवति अतः विकल्पः अस्ति विकल्पः इत्युक्ते द्वे रूपे भवतः प्रा प्लस् ऋषभीयति प्रार्षभीयति इति वृद्धि आदेशं कृत्वा प्रार्षभीयति भवति वृद्धि आदेशः अभावे किं भवति गुणादेशः भवति गुणादेशः भवति चेत् पर्षभीयति इति वदतु अभावे इत्युक्ते कः अर्थः जी वृद्धिः भावे bhava means in the presence of if vriddhi happens abhave if vriddhi doesn't happen bhava na bhava nasato vidyate bhavah na bhavo vidyate satah gitayam asti bhava means presence absence abhava is absence in the absence of vriddhi adesha gunah bhavati gunadesha bhavati Okay. bhave means if guna in the presence of vriddhi means guna vriddhi bhave if vriddhi is there vriddhi is the adesha then rupam would be prashabhiyati vriddhi abhave if vriddhi doesn't happen then gunah bhavati kimartham gunah bhavati atra tu vikalpena iti uktamev kutra uktam अस्मिन् सूत्रे वा इति अस्ति also आपिशलेः इति मुनेः प्राचीन वैयाकरणस्य नामः अपि अस्मिन् सूत्रे दत्तं मणिमहर्षिणा अतः विकल्पः अस्ति वृद्धिः विकल्पेन आगच्छति आगच्छन्ति आं जी एतत् सर्वं दृष्टमेव morning class we have seen I told in English the same thing I'm giving in Sanskritam okay all these are some of the vriddhi sandhis and next one we have time or we want to sleep now yes we can proceed ji. sorry We can proceed ji. what about others Kausalya and Shambhavi जी okay I will proceed I may stop where to stop I'll go on and on and on and on okay I think we can stop here okay we'll see tomorrow but up to this you understand whatever I taught you be clear very clear don't say just yes for my sake you understand very clearly when you ask question
You have to answer it correctly. Then only I will know that you understood. Till you understand correctly, please ask me question. You have to study also. Since we have limited time, that's why not able to make you work in the class. I just teach, but I will give I'll type and ask you to work on the class. But for that, we don't have time. Something like practicals. We don't have time for that. That's why I simply explain. Okay, please understand. But this on the up to here. Then but this on the number 5. We'll see tomorrow. Okay. अस्तु जी. Okay, ji. Did I say anything different from anything different or extra new? What I said in the morning? Kausalya and Shambhavi, you attended right in the morning class. Did I say anything new or extra than what I said in the morning? Same thing, right? Yes जी. I taught this in certain things in English in the morning. Now I taught the same thing in Sanskrit. That's all. Here I wrote that's a vritti. That vritti I wrote for your understanding. It was in English, just I converted into Sanskrit. Okay. अस्तु जी. So tomorrow we'll see this vritti. So therefore, we need to have at least 3 classes like this because you need. I think you need to be restated again and again to be programmed like this. So you need to spend some time. So please attend the class. We have 3 classes then, and Darshanani also is there. Anyway, what I teach now, it is not there for your this internal exam, coming internal exam. It is there for this month, March month. अस्तु जी. Thank you. Okay, please go through this and doubts. If the doubts are there, ask me tomorrow. Okay, ji. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. Dhanyavadah. Arpita ji, if you see what I taught in the morning, you will see the same thing I taught. I didn't teach anything different. Okay, it's the same Okay, thing. ji. Let's go through the video, listen to that.